अथ चतुर्थोऽध्यायः। अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः मनोहरः काञ्चीकरावर्जितः सर्वगुणकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कदा श्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जया रामो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्करवोऽप्यभूत् तत्सभा संस्थितानां च देकदेकात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाशराये पशुपक्षिणोऽत्र सर्वेऽपि निष्पादमा भवन्ति अधो नृलोकेन नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघ विध्वंसकरं तदैव तदा समानं भुवि नास्ति चान्यत् के विशुद्ध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमारावुचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्दिते सत्येनादितमाददूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जिताः एकापि कामचरिणो विहिंसकाः सप्ताहयज्ञेन कलौ पुनन्दिते पञ्चोग्रभावाश्चलचर्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्दिते कायेन वाचा मनसापि पादकं नित्यं प्रकुर्वन्ति षडाहनैनये परस्वपुष्टा मलिनाग्राश्रयाः सप्ताहयज्ञेन कलौ पुनन्दिते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रजायते तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमम् यत्र वर्णा स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेव पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवां लोके तत्प्रिया द्वन्द्वली स्मृता स्ववाप्यस्वामिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारदा क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्योरवमानयोः अर्थाकामास्तयोरासन् न सुखाय गृहाधिकम् पश्चाद्धर्मा समारब्धाः ताभ्यां सन्तानकेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्दं धर्मयाज्ञेन ताभ्यां नीलं तदापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो वृषम् एकदा स द्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातः तडागं समुपेदिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुमूर्तादविदग्धैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यादस्तदन्दिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः उवाच कथं रोगिषि विप्रत्वं काके चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वभावेन सञ्चितं मदीया पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजादयः प्रजा दुःखेन शून्योऽहं
प्राणां त्यक्तमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सावन्त्या सर्वदा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्द्यत्वमाश्रयेत् यद्फलं मद्गृहायादं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमदो जीवितेन मे इत्युक्त्वा सरोदोच्चैः तत्पाशं दुःखपीडितः तदा तस्य यथेश्चित्ते करुणाबोधरीयसी तद्बलाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यदि पश्चात् विप्रमुचे सविस्तरम् यदिरुवाच मुञ्जाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासना शृणु विप्रमया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च नैव च सन्तते सबलो दुःखं नवावाङ्गपुरातरा ये मुञ्जाद्य कुटुम्बासां सन्न्यासे सर्वदा सुखम् ब्राह्मणोवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् यजाम्यहं प्राणान् त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासशिष्ट एव हि गृहस्थश्चरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रके दुर्गतः कष्टं विधिलेखविमार्जनात् यास्यसि सुखं पुत्रात् यदा दैवगतोद्यमः अतो हरेण युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं तद पुत्रो भविष्यति सत्यं शौचं दया दानम् एकभक्तं तु भोजनं वर्षावधिष्ठिया कार्यं तेन पुत्रो निर्मलः एवमुक्ता ययौ योगी विप्रस्तु गृहमागतः पत्न्या पाणौ बलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिलादस्य सख्यग्रे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भस्य गर्भेणाररुन्दिता स्वल्पभक्षं तदोऽशक्तिः गृहकार्यं कथं भवेत् दैवाधारी व्रजे ग्रामे पलाये गर्भिणी कथं सुगमन्निवसे गर्भः तं कुक्षे कथम् उत्सृजेत् तिर्यच्छेदागतो गर्भः तदा मे मरणं भवेत् प्रसूदौ दारुणं दुःखं सुकुमारी कथं सखे मन्दाया मयि सर्वस्वं ननादा संहरेत् तदा सत्यशौचादिनियमः दुराराध्यस्तदिश्यते लालने पालने दुःखं प्रसूदायाश्च वर्तते वन्द्या वा विधवा नारी सुखिनी चेदि मे मतिः एवं कुतर्कयोगेन तद्बलं नैव भक्षितं पत्या पृष्टं बलं भुक्तं चेदितयोरिदम् एकदा भगिनी तस्याः तद्गृहं स्वेच्छया गदा तदग्रे कथितं सर्वं चिन्तेयं महतीहि मे दुर्बलाकेन दुःखेन तनुजे करवाणि किं साब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूदितः तावत्कालं स्वगर्भेव गुप्ता तिष्ठगृहे सुखं वित्तं त्वं मत्पदे यच्च सदे दास्यति बालकम् श्रामासिको मृतो बाल इति लोको भविष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयद्वेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तदैव स्त्री स्वभावदः कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं जगस्ये दुन्दुलिं ददौ तया च कथितं भर्त्रे प्रसूदः सुखमर्भगः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् दानं द्विजातिभ्यो जातकर्म विदायत गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बभूव भर्तुरग्रे अब्रवीत् वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्स्वसूष्टं प्रसूताय मृतो बालस्तु वर्तते तामागाय विग्रेण सा देवं पोषयिष्यति पदिना
तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य दुन्दुकारीति नाममात्रा प्रतिष्ठितम् त्रिमासे निर्गते चाद साधेन सुषुवेद्भगम् सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारं स्वयमाददे मत्वाश्चर्यं जना सर्वे दिदृक्षार्थं समागताः योधयोधराजाद आत्मदेवस्य पश्यत देन्वा बालप्रसूदस्तु देवरूपीति कौतुकम् न ज्ञातं तद्रहस्यं तु केनापि विधियोगदग गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कालेन तौ जातौ तरुणौ तनयामुखौ गोकर्णः पण्डितो ज्ञानी दुन्दुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्जितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनम् चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्भगान् धृत्वा सद्यः कूपेऽन्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तस्वसङ्गदः तेन वेश्यापुसङ्गेन पित्यं वित्तं तु नाशितम् एकदा विदरौ दाढ्य पात्राणि स्वयमाकर तद्विदा कृपणः प्रोच्चैः धनहीनोरुरोदः वन्द्यत्वं नु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहये प्राणां त्यजामि दुःखेन आकष्टं मम संस्थितम् तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः संसारो दुःखरूपी विमोहकः सुदर्कस्य धनं दस्य स्नेहवान् जगदीशम् न चेन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देवोऽयं सर्वं त्यक्त्वावनं व्रज तद्वाक्यं तु समागर्ण्य गन्तुकामपिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धपङ्गुरहंसटः कर्मणावदितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहे अस्ति मां सरुधिरे अभिमतिं त्यजत्वं जायासुदादिषु सदा ममतां विमुञ्ज पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् यदि कामदृष्टान् अन्यस्य दोषगुणचिन्तनमाशु मुग्धा सेवाददारसमभो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमधिर्गतषष्टिवर्षक युक्तो हरेरनुदिनं परिचर्ययासो श्रीकृष्णमापनियतं दशमस्य पाठात् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः।